नमस्काराः बन्धवः सिद्धान्तकौमुद्याः भवादिप्रकरणपाठे भवतां सर्वेषां स्वागतम् अस्ति। अद्य सप्तषष्ट्यधिकशततमः पाठः प्रारभ्यते। विगते पाठे क्षरसञ्चलने इति पर्यन्तं धातूनां रूपाणि उक्तानि। ततः अग्रे शः मर्षणे इत्यारभ्य अद्य केषाञ्चित् धातूनां रूपाणि उच्यन्ते। तत्र ग्रन्थे उल्लेखोऽस्ति अथ द्वावनुदात्तेतौ। अग्रे कथ्यमानौ द्वौ धातु अनुदात्तेतौ स्तः। अनुदात्तेत्वात् आत्मनेपदिनौ स्तः। तयोः प्रथमः शः मर्षणे। मर्षणे सहने मृषतितीक्षायाम् इति धातुरस्ति। मृष धातोः अर्थः तितिक्षा, सहिष्णुता, शीतोष्णादि द्वंद्व सहिष्णुता तितिक्षा। तो सहिष्णुतायाम् अर्थे मृष धातुः वर्तते, तस्मिन्नेव अर्थे मर्षणे अर्थे अयं सः धातुः वर्तते। श्रोपदेशः अस्ति धात्वादेः शः सः मूर्धन्यस्य षकारस्य दन्त्यः सकार आदेशो भवति। तेन सः धातोः रूपाणि जायन्ते आत्मनेपदे। लटि सहते सहेते सहन्ते, सहसे सहेथे सहध्वे, सहे सहावहे सहामहे। अस्य धातोः रूपस्य प्रयोगः सुन्दरः लभ्यते नीतिशतके। मौनान्मूकः प्रवचनपटुर्वातुलो जल्पको वा क्षान्त्याभीरुर्यदि न सहते प्रायशो नाभिजातः। अत्र सहते इति प्रयोगः अस्ति। सेवाधर्मस्य वर्णनं वर्तते। सेवकः यदि सहनशीलो भवति क्षान्तिमान् तदा उच्यते अयं भीरुरस्ति, क्षान्त्या भीरु। यदि न सहते सहनशीलो न भवति चेत् उच्यते नाभिजातः। अभिजातः नास्ति, कुलीनो नास्ति। सेवाधर्मः परमगहनो योगिनामप्यगम्यः अन्तिमः चरणः अस्ति। अभिज्ञानशाकुन्तलेऽपि आश्रमवर्णने सुन्दरः प्रयोगः अस्ति। विश्वासोपगमादभिन्न गतयः शब्दं सहन्ते मृगा स्तोयाधारपथाश्च वल्कलशिखा निःस्यन्दरे काङ्किता। आश्रमप्रदेशस्य वर्णनम् अस्ति। मृगाः शब्दं सहन्ते। रथ शब्दं श्रुत्वा न पलायन्ते भीत्या। विश्रब्धाः यत्र स्थिताः तत्रैव तिष्ठन्ति। कथं? रथ शब्दं श्रुत्वा कोलाहलं श्रुत्वा तेषां भयं कथं न जायते? तत्र कारणम् उक्तं विश्वासोपगमात्। यतो हि एते मृगाः आश्रमवासिनः सन्ति। आश्रमे कस्माच्चिदपि किमपि कदापि भयं
न भवति। ते मृगाः अपि आश्रम परिवारस्यैव सदस्याः इव वसन्ति। सर्वे ऋषयः ऋषिकुमाराः तान् मृगान् स्निह्यन्ति। अतः कस्माच्चिदपि पुरुषात् कस्मादपि शब्दात् ते भीताः न भवन्ति। विश्वासोपगमात् अभिन्नगतया तेषां मृगाणां गतिः अभिन्नैव भवति। यथा गतिः पूर्वम् आसीत् तथैव रथागमनानन्तरम् अपि अस्ति। अतः ते शब्दं सहन्ति, न बिभ्यति। सुन्दरं वर्णनम् अस्ति। लटि रूपाणि उक्तानि। लिटि एत्वाभ्यास लोपो भविष्यतः। सः धातुर्लिटि लिटः स्थाने प्रथम पुरुषैकवचने आत्मनेपदे तादेशे तस्य एषादेशे अनुबन्धलोपे सः धातुर् द्वित्वे पूर्वस्य अभ्यास संज्ञायां हलादिशेषे स सः ए इत्यत्र एत्वाभ्यास लोपो भवतः। अतः एक हल मध्ये नादेशादेर लिटि अभ्यासस्य स इत्यस्य लोपे उत्तरखंडे अकारस्य एकारे सेह इति रूपं भवति। तत्र प्रत्यययोजनायां रूपाणि भवन्ति। सेहे सेहाते सेहिरे सेहिषे सेहाथे सेहिध्वे सेहे सेहिवहे सेहिमहे। सेहिध्वे इत्यत्र रूपद्वयं भविष्यति। विभाषेटः इति विकल्पेन धत्वमपि भविष्यति। विभाषेटः इणः परो य इट् तस्मात् परेषां शीध्वं लुङ् लिटां धस्य मूर्धन्यो वा स्यात्। अतः सेहिध्वे सेहिध्वे इति रूपद्वयम्। अग्रे लुटि लकारे सह धातोर्लुटि लुटः स्थाने प्रथम पुरुषैकवचने तादेशे शपं बाधित्वा स्य तासि लृलुटोः इति तासि प्रत्यये तासः आर्धातुकत्वात् वलाद्यार्धातुकत्वेन आर्धातुकस्य वलादेः इति नित्यम् इडागमे प्राप्ते तं बाधित्वा इड विकल्पार्थं सूत्रमस्ति। किं पूर्वम् आगतम् अस्ति सूत्रम् तीषसः लुभ रुष ऋषः। ईश सह लुभ रुष ऋष एतेभ्यः धातुभ्यः परस्य ति तकारादेः अर्धातुकस्य इड विकल्पेन भवति। स्वरति सूति सूयति धूयोदितो वा इति सूत्रात् वा इत्यनुवृत्तेः। अत्र तकारादिः आर्धातुकः वर्तते। तास् बलादिः अस्ति। बलादित्वात् नित्यम् इडागमः यः प्राप्तः तं बाधित्वा तीषशः लुभरुषऋषः इत्यनेन विकल्पेन इडागमो भवति। इडागम पक्षे तव प्रत्ययस्य डादेशे दित्वात् तासः आसभागस्य ठेः लोपे दित्व सामर्थ्यात् भत्वा भावेपि रूपं जातं सह ई त आ सम्मेलने सहिता सहिता सहितारौ सहितारः सहितासे सहिता साथे सहिताद्वे सहिताहे सहितास्महे सहितास्महे। इडभाव पक्षे किं रूपम्? इडभाव पक्षे सह तास् तो प्रत्ययस्य डादेशे डित्वात् तासः तासः आसभागस्य लोपे किं रूपं जातं? सह ता त आ सम्मेलने ता सह ता इत्यत्र सह धातोः हकारस्य स्थाने होढः इति
ढकारादेशो भवति झलि तकारे परे धत्वे किं रूपं जातं षड् ता ढकारः अस्ति झष् तस्मात् परः अस्ति तकारः तस्य तकारस्य धकारादेशो भवति झषस्तथोर्धोधः झषः परयोः तथयोर् धकारादेशो भवति तकारस्य धकारादेशे जाते किं रूपं जातं षड् धा इति रूपं जातम् इदानीं ढकारस्य योगे धकारस्य ष्टुत्वं भवति ष्टुनाष्टुः ष्टुत्वे धकारस्य ढकारो भवति किं रूपं जातं षड् ढा ढो ढे लोपः ढकारे परे पूर्वस्य ढकारस्य लोपो भवति लोपे कृते किं रूपं जातं स ढा षड् इति ढकारस्य तु लोपः संजातः तो धातौ स इत्येव अवशिष्टम् अग्रे तासा सह तकार प्रत्ययस्य टिभागलोपेन तासः टिभागलोपेन ता इति रूपम् अस्ति स ढा इति रूपम् अस्ति अत्र धातोः अकारस्य ओत्वविधानार्थं सूत्रम् अस्ति तत् सूत्रम् उपन्यस्यते सहि बहोरोदवर्णस्य अत्र सूत्रे सहि बहोः इति एकं पदम् ओत् इति द्वितीयम् अवर्णस्य इति तृतीयम् सहि बहोः इत्यत्र षष्ठी द्विवचनम् ओत् इति प्रथमैकवचनम् अवर्णस्य इति षष्ठ्यैकवचनम् किं भवति अनेन सूत्रेण ओत् ओकारादेशो भवति कस्य सहि बहोः अवर्णस्य सः धातोः वह धातोश्च यः अवर्णः अकारः तस्य अकारस्य स्थाने ओकारः आदेशो भवति कदा भवति ढ्रलोपे पूर्वस्य दीर्घोणः इति सूत्रात् ढ्रलोपे इत्यस्य भागः ढलोपे इति अनुवर्तते ढलोपे सति रेफलोपस्य तु अन्वयो भवितुं नार्हति यतः सहि बहोः धातोः रेफः नास्ति तस्य लोपकल्पनापि कर्तुं न शक्यते अतः हकारस्य ढत्वेन यः ढकारः तस्य ढकारस्य ढकारे परे यो लोपो भवति तस्मिन् लोपे सति किं भवति अनयोः सहि बहोः धात्वोः अकारस्य स्थाने ओकारादेशो भवति अत्र सूत्रम् इदं घटते स ढा इति रूपम् अस्ति अत्र ढकारे परे धात्ववयव ढकारस्य लोपः संजातः अस्ति अतः तस्मिन् ढकार लोपे सति सः धातोः अवयवः यः अकारः स इत्यत्र अकारः तस्य अकारस्य स्थाने ओकारादेशो भवति अकारस्य ओकारे कृते किं रूपं जातं सो ढा मेलने रूपाणि भवन्ति सोढा सोढारौ सोढारः सोढासे सोढा साथे सोढाद्वे सोढाहे सोढास्महे सोढास्महे एवं च लुटि रूपद्वयं जातम् लृटि नित्यम् इडागमो भवति विकल्पस्तु तादेः बलादेः अर्धातुकस्य आसीत् लृटि नित्यम् इडागमे एकविधम् एव रूपं सहिष्यते सहिष्येते सहिष्यन्ते सहिष्यसे सहिष्येते सहिष्यध्वे सहिष्ये सहिष्यावहे सहिष्यामहे लोटि सहतां सहेतां सहन्तां सहस्व सहेतां सहध्वं सहै सहावहै सहामहै लङि असहत असहेतां असहन्त
असहथाः असहेथाम् असहध्वम् असहे असहावहि असहामहि। विधिलिंगी सहेत सहेयाताम सहेरन सहेथाः सहेयाथाम सहेध्वम सहेय सहेवहि सहेमहि। आशीर्लिंगी सहिशिष्ट सहिशीयास्ताम सहिशीरन सहिशिष्ठाः सहिशीयास्थाम सहिशीध्वम सहिशीध्वम सहिशीय सहिशीवहि सहिशीमहि। लुंगी असहिष्ट असहिषाताम असहिषत असहिष्ठाः असहिषाथाम असहिध्वम असहिध्वम असहिषि असहिष्वहि असहिष्महि। लृङि असहिष्यत असहिष्येताम् असहिष्यन्त असहिष्यथाः असहिष्येथाम् असहिष्यध्वम् असहिष्ये असहिष्यावहि असहिष्यामहि। पंक्तिरस्ति परिनिविभ्यः इति षत्वं परिशहते। सहते इत्यत्र परि नि वि इति एतेषां त्रयाणाम् उपसर्गाणां योगे त्रिभ्यः अपि प्रत्येकम् उपसर्गात् परस्य प्रत्येकस्मात् उपसर्गात् परस्य सह धातोः सकारस्य षत्वं भवति। सूत्रमस्ति परिनिविभ्यः सेव सीत साय सीबु सह सुट् स्तुष्वञ्जाम्। तत्र सह इति धातुः पठितः अस्ति। परिनिविभ्यः सेव सीत साय सीबु सह सुट् स्तुष्वञ्जाम् इति सूत्रेण परि इति उपसर्गात् परस्य नि इति उपसर्गात् परस्य वि इति उपसर्गात् च परस्य सहतेः सकारस्य मूर्धन्यादेशो भवति। अतः एव शोपदेशः कृतः अस्ति। अतः एव परिशहते निशहते विशहते एतादृशानि रूपाणि भवन्ति। तत् स्मारितं ग्रन्थे परिशहते। सेहे इति लिटि सहिता इति लुटि तिशहेति वेट् विकल्प विकल्पेन इडागमो भवति इति स्मारितम्। इडभावे ढत्व धत्व श्रुत्व ढलोपाः कानि कानि कार्याणि भवन्ति तानि सर्वाणि उक्तानि एव। सहिरहो दो सहिरहो दवर्णस्य अनयोः अवर्णस्य ओत् स्यात् ढलोपे सति। अस्य सूत्रस्य अर्थः अपि पूर्वं व्याख्यातः एव। रूपम् अपि साधितं षोढा इति। अन्येषां लकाराणां रूपाणि अपि उक्तानि। अत्र अग्रे सूत्रमस्ति सोढः। षत्वनिषेधार्थम् इदं सूत्रम् अस्ति। अनेन सूत्रेण किं भवति? परिनिविभ्यः इति सूत्रेण प्राप्तस्य षत्वस्य मूर्धन्यादेशस्य निषेधो भवति। सोढः इत्यस्य कः अर्थः उच्यते? षोढरूपस्य सहेः। सह धातोः यत्र षोढ इति रूपं जायते तत्र षोढरूपतां प्राप्तस्य सह धातोः षत्वं न स्यात्। सस्य दन्त्यस्य सकारस्य स्थाने मूर्धन्यादेशो न भवति। यथा परिशहते इत्यत्र जातः मूर्धन्यादेशः तथा यत्र सह धातोः षोढ इति रूपं जायते यथा लुटि लकारे षोढा सोढारो सोढारः इत्यादिषु प्रयोगेषु षोढ इति रूपं कस्य वर्तते? सह धातोः वर्तते। तस्य सह धातोः सकारस्य मूर्धन्यादेशो न भवति। अतः परिषोढा इत्यत्र परिनिविभ्य इति सूत्रेण प्राप्तस्य षत्वस्य सोढः इति सूत्रेण षत्वनिषेधे दन्त्यः एव सकारः भवति।
परिसोढा निसोढा विसोढा एवं प्रकारेण तत्र षत्वं न भवति। एवं च अग्रे सूत्रमस्ति शिवादीनां वाड्व्यवायेपि। इदं सूत्रमपि अटः व्यवधाने अपि षत्वं विकल्पेन विधातुं सूत्रमस्ति। अत्र सूत्रे शिवादीनाम् इति षष्ठी बहुवचनान्तं पदं, वा इति अव्ययम्, अड्व्यवाये इति सप्तम एकवचनान्तम्, अपि इति अव्ययम् एवं चत्वारि पदानि सन्ति। परिनिविभ्यः इति सूत्रात् परिनिविभ्यः इति पदम् अनुवर्तते। किंच वा इति अत्रैव सूत्रे वर्तते, अड्व्यवायेपि इति अत्रैव वर्तते, तर्हि एकमेव अनुवृत्तिरस्ति परिनिविभ्यः इति। सूत्रस्य अर्थो जायते परिनिविभ्यः परेषां शिवादीनां सस्य शो वा स्यात् अड्व्यवायेपि। अतः व्यवधाने सत्यपि परि इति उपसर्गात् परस्य, नि इति उपसर्गात् परस्य, वि इति उपसर्गाच्च परस्य सह धातोः सकारस्य षत्वं विकल्पेन भवति। अड्व्यवधाने अप्राप्तं षत्वम् अनेन विकल्पेन विधीयते। अप्राप्त विभाषा इयम्। यद्यपि अड्व्यवधानम् अस्ति तथापि तस्य व्यवधाने सत्यपि शिवादीनां के सन्ति शिवादयः परिनिविभ्यः सेव सित सय अतः परम शिबु सह सुट स्तु स्वञ्जाम पंच तसन तत्र सुट तु आगमः अस्ति, चत्वारः धातवः सन्ति। शिबु सह एतौ द्वौ धातु, ततः सुट आगमः, ततः स्तु स्वञ्ज एतौ द्वौ धातु। एतेषां पञ्चानाम् अडागम व्यवधानेपि षत्वं विकल्पेन भवति। लङि लकारे, लुङि लकारे, लृङि लकारे च अटः व्यवधानं भवति। तत्रापि विकल्पेन षत्व विधानार्थम् इदं सूत्रम् अस्ति। अतः अस्य सूत्रस्य उदाहरणं भवति पर्यसहत पर्यसहत। असहत इति लङि रूपं, तत्र परि इति उपसर्ग योगे परि असहत, यणादेशे पर्यसहत। अत्र परिनिविभ्यः इत्यनेन अडागम व्यवधानात् षत्वम् अप्राप्तं, तस्य षत्वस्य विकल्पेन विधानम् अनेन सूत्रेण क्रियते। शिवादीनां वाड् व्यवायेपि इत्यनेन अटि षत्वे सति पर्यसहत इति मूर्धन्य विशिष्टं रूपं, षत्वाभावे पर्यसहत इति दन्त्य विशिष्टं रूपम्। एवं च लङि लकारे यथा तथैव लुङि लकारे अपि असहिष्ट इत्यत्र परि वि नि एतेषां योगे पर्यसहिष्ट पर्यसहिष्ट। एवं लुङि लकारे अपि असहिष्यत इत्यत्र परि इति योगे पर्यसहिष्यत पर्यसहिष्यत। एवं रूपद्वयं भवति। एवं प्रकारेण सह धातोः निरूपणं रूपाणां साधनम् उदाहरणं च संजातम्। अग्रे अस्ति रम धातुः रम क्रीडायाम्। कुत्रचित् ग्रन्थे रमु क्रीडायाम् इति वर्तते, उदित वर्तते, कुत्रचित् च उदित नास्ति। यदि उदित अस्ति तर्हि उदित्वस्य फलं त्वायाम् इति विकल्पः। क्रीडायाम् अर्थे रम धातुः वर्तते, अयमपि आत्मनेपदी अस्ति। तर्हि अस्य लटि रूपाणि रमते रमेते रमन्ते रमसे रमेते रमध्वे रमे रमावहे रमावहे।
अस्मादेव रम धातोः राम शब्दः रमन्ते योगिनो यस्मिन् नित्यानंदे चिदात्मनि इति राम पदेनासौ परब्रह्माभिधीयते। रमन्ते योगिनो यस्मिन् स रामः कः परब्रह्म। अधिकरणे अर्थे घञ् प्रत्यये सति राम शब्दः सिद्ध्यति। रमयति इति रमा ण्यन्तात् रमि धातुः अयं मान्तः वर्तते धातुः, अतः मितां ह्रस्वः इत्यनेन मित्वात् ह्रस्वो भवति णौ परतः रम धातुः णिचि णे हणित्वात् उपधा वृद्धौ राम ई अमन्तत्वात् जनि ज्रीष् क्नसुरञ्जो मन्ताश्च इति मित्संज्ञा मित्वात् मितां ह्रस्वः इति उपधायाः आकारस्य ह्रस्वः रमि इति धातुः जायते, तस्मात् रमि धातोः लटि रमयति इति रूपम्। तस्मात् पचादित्वात् अचि प्रत्यये स्त्रीलिङ्गे टापि रमा इति रूपम्। अस्य रामशब्दस्य प्रयोगः बाहुल्येन वर्तते सर्वासु विभक्तिषु। रामो राजमणिः सदा विजयते। प्रथमा रामं रमेशं भजे, द्वितीया रामेणाभिहता निशाचरचमू, तृतीया रामाय तस्मै नमः, चतुर्थी रामान्नास्ति परायणं परतरं, पंचमी रामस्य दासोऽस्म्यहं, षष्ठी रामे चित्तलयः सदा भवतु मे, सप्तमी भो राम मामुद्धर, संबोधने प्रथमा। एवं राम शब्दस्य प्रयोगः वर्तते। रमा शब्दस्तु नितरां प्रसिद्धः, रमा लक्ष्मीः। भवतां ग्रन्थोऽपि वर्तते, प्रौढानां मनांसि रमयति या सा प्रौढमनोरमा, सिद्धान्तकौमुद्याः टीका बालमनोरमा। तर्हि रमधातोः सर्वेषु लकारेषु यानि रूपाणि तानि अग्रिमपाठे निगदिष्यन्ते। अत्रैव भवतु पाठविरामः। ओम शान्ति शान्ति।